इन्द्रचन्द्रमुख्यवृन्दारकेन्द्रवन्दितानन्दचन्द्र रामचन्द्रपादपङ्कजं मुदा सुन्दरहृदयारविन्दपूजनोत्सुकं गुरुं वारदेन्द्रसंयमीन्द्रमञ्जसा भजाम्यहम् भक्तियुक्तभक्तवर्गमुक्तिमार्गदर्शनं विभक्तवेदवादने सुशक्तमीढ्यमेव हि अभुक्तविषयजं सुखं क्षितीन्द्रसन्नुतं गुरुं वारदेन्द्रसंयमीन्द्रमञ्जसा भजाम्यहम् पदारविन्दसेविनामुदारसिद्धिदायकं विदारितारिसञ्चयं शमादिसत्यसद्गुणम् प्रदायिनं सुसम्पदं निजान्तिवासिनां गुरुं वारदेन्द्रसंयमीन्द्रमञ्जसा भजाम्यहम् प्रविष्टवादिदूषणं विशिष्टवेदभूषणं विशिष्टकामशोषणं समस्तशास्त्रभूषणम् विशिष्टभक्तपोषणं सता भवाब्धितारणं वारदेन्द्रसंयमीन्द्रमञ्जसा भजाम्यहम् समस्ततन्तकोविदं नितान्तसेविनां नृणां सुपुत्रमित्रसम्पदाद्यभीष्टसम्प्रदायकम् कुष्टकम्पतन्द्रमुख्यदोषयूथहारिणं वारदेन्द्रसंयमीन्द्रमञ्जसा भजाम्यहम् स्नानमौनध्यानव्याख्यानप्रवचनारतं ध्यानयुक्तयोगकर्मकामनाविवर्जितम् मानवादिकाम्यभीष्टदं यतीश्वरं गुरुं वारदेन्द्रसंयमीन्द्रमञ्जसा भजाम्यहम् ध्यानगम्य राघवाङ्घ्रिपङ्कजं सुपूजकं कामनाप्तभीमनामकस्य तीर्थमाश्रिणम् हेमवद्विभासमानकोमलाङ्गकं गुरुं वारदेन्द्रसंयमीन्द्रमञ्जसा भजाम्यहम् इन्दुवदनमिन्दिरापदे पदाब्जमधुकरं इन्द्रनीलभासवृन्दावने विराजितम् मन्दहासयोषितां सुपुत्रदं जगद्गुरुं वारदेन्द्रसंयमीन्द्रमञ्जसा भजाम्यहम् वरदेन्द्रयतीन्द्राणाम् अष्टकं भक्तिपूर्वकं यः पठेत् शृणुयाद्वापि स याति परमां श्रियम् त्रिकालमेककालं वा यः पठेन्नियमावृतः ज्वरापस्मारकुष्ठादितापज्वरनिवारणम् अष्टकं वरदेन्द्राणां भक्त्या पठति यो नरः ऐहिकामुष्मिके लोके सुखं प्राप्नोत्यसंशयः।